शान्तिकरणम्। ॐ शन्न इन्द्राग्ने भवतामवोभिः शन्न इन्द्रावरुणारातहव्या शमिन्द्रा सोमा सुविताय संयोः शन्न इन्द्रापोषणावाजसातो। ॐ शन्नो भगः शमुनः शंसो अस्तु शन्नः पुरन्धे शमुसन्तु रायः शन्नः सत्यस्य सुयमस्य शंसः शन्नो अर्यमा पुरुजातो अस्तु। ॐ शन्नो धाता शमुधर्ता नो अस्तु शन्न उरोचे भवतु स्वधाभिः शं रोदसे बृहते शन्नो अद्रिः शन्नो देवानां सुहवानि सन्तु। ॐ शन्नो अग्निर्ज्योतिरनेको अस्तु शन्नो मित्रावरुणावश्विनाशं शन्नः सुकृतां सुकृतानि सन्तो शन्न ईशिनो अभिवातु वातः। ॐ शन्नो द्यावा पृथिवी पूर्वहूतौ शमन्तरिक्षं दृशयेनो अस्तु शन्न ओषधेर्वनिनो भवन्तु शन्नो रजसस्पतिरस्तु जिष्णुः। ॐ शन्न इन्द्रो वसुभिर्देवो अस्तु शमादित्येभिर्वरुणः सुशंसः शन्नो रुद्रो रुद्रेभिर्जलाशः शन्नस्त्वष्टाग्नाभिरिह शृणोतु। ॐ शन्नः सोमो भवतु ब्रह्म शन्नः शन्नो ग्रावाणः शमुसन्तु यज्ञाः शन्नः स्वरोणामृतयो भवन्तु शन्नः प्रश्वासं वस्तु वेदिः। ॐ शन्नः सूर्य उरुचक्षा उदेतु शन्नश्चतस्रा प्रदिशो भवन्तु शन्नः पर्वता ध्रुवयो भवन्तु शन्नः सिन्धवः शमुसन्त्वापः। ॐ शन्नो अदितिर्भवतु व्रतेभिः शन्नो भवन्तु मरुतः स्वर्गाः शन्नो विष्णुः शमुपोषानो अस्तु शन्नो धवित्रं शं वस्तु वायुः। ॐ शन्नो देवः सविता त्रायमाणः शन्नो भवन्तु शसो विभातेः शन्नः पर्जन्यो भवतु प्रजाभ्यः शन्नः क्षेत्रस्य पतिरस्तु शम्भुः। ॐ शन्नो देवा विश्वदेवा भवन्तु शं सरस्वते सह धेभिरस्तु शमभिषाचः शमुरातिशाचः शन्नो दिव्याः पार्थिवाः शन्नो अप्याः। ॐ शन्नः सत्यस्य पतयो भवन्तु शन्नो अर्वन्तः शमुसन्तु गावः शन्नर्भवः सुकृतः सुहस्ताः शन्नो भवन्तु पितरो हवेषो। ॐ शन्नो अजयेकपाद्देवो अस्तु शन्नो हिर्बुद्ध्या शं समुद्रः शन्नो अपान्नपात्पेरुरस्तु शन्नः पृष्टिर्भवतु देवगोपा। ॐ इन्द्रो विश्वस्य राजते शन्नो अस्तु द्विपदे शं चतुष्पदे। ॐ शन्नो वातः पवतां शन्नस्तपतु सूर्यः शन्नः कनिक्रदद्देवः पर्जन्यो अभिवर्षतो। ॐ अहानिशं भवन्तु नः शं रात्रेः प्रतिधीयताम् शन्न इन्द्राग्ने भवतामवोभिः शन्न इन्द्रावरुणारातहव्या शन्न इन्द्रापोषणावाजसातो शमिन्द्रा सोमा सुविताय संयोः। ॐ
शन्नो देवीरभिष्टया आपो भवन्तु पीतये शय्योरभिस्रवन्तु नः ॐ द्यौः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ॐ तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत् पश्येम शरदः शतं जीवेम शरदः शतं शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमदीनाः स्याम शरदः शतं भूयश्च शरदः शतात् ॐ यज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु ॐ येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विदथेषु धीराः यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु ॐ यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्न ऋते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु ॐ येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु ॐ यस्मिन् ऋचः सामयजोंषि यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिश्चित्तं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु ॐ सुशारथिरश्वानि वयन्मनुष्यान् नेनीयते भेषुभिर्वाजिन इव हृत्प्रतिष्ठं यदजिरं जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु ॐ स नः पवस्व शं गवे शं जनाय शमर्वते शं राजन्नोषधीभ्यः ॐ अभयं नः करत्यन्तरिक्षमभयं द्यावा पृथिवी उभे मे अभयं पश्चादभयं पुरस्तादुत्तरादधरादभयं नो अस्तु ॐ अभयं मित्रादभयममित्रादभयं ज्ञातादभयं परोक्षात् अभयं नक्तमभयं दिवानः सर्वा आशा मम मित्रं भवन्तु इति शान्तिकरणम्।